अरिष्टनेमहि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। भोजन हरि ओम मानाभ्या आसीदन्तरिक्षगुंशिष्णोऽद्य समवर्तता पद्म्यान् भूमिदिशः श्रोता तथा लोकान् अकल्पयन्नो अन्नपूर्णे सदा पूर्णे शङ्करं प्राणवल्लभे ज्ञानवैराग्यसिद्धार्थां भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्तस्य स्वदेशो भवनत्रयम्। ॐ सहना भवतु सहनो भुनक्तु सवीरं कर्वावहै तेजस्विनामदितामस्तु मा विद्विषावहै। ॐ शांति शांति शांति। गीता के कुछ सार। क्लेब्यम्मा स्मगमपाठ नैतत्त्वयुपपद्यते क्षुद्रहृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपः नैनं छिदन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्तापो न शोषयति मारुता सुख दुखे समे कृत्वा लाभालाभो जयाजयो ततो युद्धाय युजस्व नैवं पापमवाप्स्यसि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्तु कर्मणि यद्यत् आचरति श्रेष्ठ तत्तद् एव तरो जनः सा यत् प्रमाणं कुरुते लोकस्तद् अनुवर्तते सक्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारत कुर्यादविद्वान् तथा सक्ता चिकेषु लोकसङ्ग्रहम् यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अव्यक्तानवधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। विष्णु सहस्रनाम। ओम शुक्लं वरदनं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुखतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ओम नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरस्तान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम् को धर्मः सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं सवेरच्चेन नः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं देवतं देवतानां च भूतानां यो वयः पिता यतः सर्वाणि भूतानि भवत्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशो भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामाहृदयं तस्य सान्तर्थ्ये विनियोज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायण
नब्दा भक्ति ले लो, नब्दा भक्ति, नब्दा भक्ति। बहुत बहुत बधाई, बहुत बहुत शुभकामनाएं। शैले शैले न माणिक्यम मौत्यम न गजे गजे।